भविष्य पुराणम मध्यम पर्व प्रथम भाग अष्टादशोध्याय होमार्थक द्रव्य प्रमाण वर्णनम सूतोवाच अथातो होम द्रव्याणाम प्रमाणम अभिधीयते प्रमाणे च प्रमाणे च निष्फलं भवति ध्रुवम् कर्षमात्रं घृतं होमे शुक्तिमात्रं पयस्मृतं तत्समं पञ्चगव्यं च दधि दुग्धं तथा मधु मुष्टिमानेन पृथुका लाजास्युर्मुष्टिसंमिताः शर्करा मुष्टिमात्रा च शर्करातोलकं विदुः त्रितोलकं गुडं विद्यात् इक्षुपर्वविधिर्भवेत् एकैकं पत्रपुष्पाणि शालुकस्य त्रिमुष्टिकम् एकलग्ने च जुहुयान् न पृथक् जुहुयात् क्वचित् सवृन्तकं जपपुष्पं केशरं तत्सवृन्तकम् एकैकशश्च पद्मानां जलजानां तथैव च जीवन्त्यफलमानेन पिष्टकानां प्रसंख्यया वसन्तकं धात्रिमाने मोदकस्य प्रमाणतः एकैकशफलानां च मातुलिङ्गत्रिखेडकम् अष्टधा नालिकेरस्य पनसं दशधा भवेत् पद्मबीजप्रमाणेन कूष्माण्डं चाष्टधा भवेत् उर्वारुकं चाष्टधा च गुडुची चतुरङ्गुलं पूगमाणं च मांसस्य सगुडं तत्र दृश्यते अन्यत्र बदरीमानं तिन्दुकं च त्रिधा कृतं काष्ठं प्रादेशमात्रं स्यात् ऊर्ध्वायाश्च त्रिपत्रकम् भोर्जपत्रं च गृह्णीयाच्छमीं प्रादेशमात्रिकां व्रीहयो मुष्टिमात्रा स्युः शुक्तिमानेन सर्षपाः मरीचा स्युर्विमानेन मृणालं चाथ मूलकम् सप्तखण्डं च वार्ताकं त्रिपुष्टं च त्रिधोदितं चन्दना गुरुकर्पूर कस्तूरी कुङ्कुमाणि च तित्तिडी बीजमानेन समुद्दिष्टानि देशिकैः समीदाप्लवनेत्र्यङ्गतिलानामपि मध्यतः दशकं प्लावनेनैव सहस्राणां शतं विना एवं व्रीहिप्लावने च काष्ठवादी श्रुदण्डकम् प्रोक्षणं मृदुपुष्पाणां लतादीनां तथैव च पायसान्ने तथान्ने च मोदके पिष्टकेऽपि च शाल्यासक्तेन जुह्यात् व्यत्यये व्यत्ययं फलम् बिल्वपत्रस्य प्लवनं दण्डं हित्वा च प्लावयेत् वृन्तस्संप्लावनादेव फलं हरति राक्षसः बिल्वपत्रस्य पूर्वार्धप्राप्तमात्रेण योजयेत् पत्रत्रयं तथा होमे चिन्ने भिन्नेति दूषणं न द्वित्रिप्लवनं कुर्यात् कृत्वा याति रसातलं तस्माच्च पुत्र
पुत्र शिष्याद्यैर् ब्रह्मणैस्तत्व कोविदैः पूर्वाशाभिमुखो भूत्वा पावयेच्च यथाक्रमात् न न्यूनं नाधिकं कुर्यात् चान्तिपक्ष उदङ्मुखः पायसान्यन्यदेवेषु यत्नेन परिवर्जयेत् न चाग्नौदापयेद् यत्नात् एतेभ्यः प्रतिपादयेत् कनिष्ठाङ्गुलीमासाद्य प्रकुर्यात् पर्वभूषणम् गुणधोरकमानेन तावद्धोमगतिर्बुधाः अङ्गुलैर्द्वित्रिचतुरैः पत्रहोमाकृतिक्रमात् अङ्गुलैर्द्वित्रिचतुरैः पत्रहोमाकृतिक्रमात् इति श्री भविष्य महापुराणे मध्यम पर्वणि प्रथम भागे अष्टादशोऽध्यायः।